अथ तृतीयोऽध्यायः। हरिः ॐ। मासुः सिसानो वृषभो न भीमो घनाघनः शोभणस्सरेखणीनाम्मा सङ्क्रन्दनो निमिख एकवीरः शतगुसेना अजयत्साकमिन्द्रः सङ्क्रन्दनेनानिमिषेण जिष्णुना जुत्कारेण दुष्यवनेन धिष्णुना तदिन्द्रेण जयत तत्सहध्वं जिउधो नर इखुहस्तेन विष्णा स इखुहस्ते हे शनिखङ्गिभृवसि सगुं स्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टजित्सोमपाबाहुसद्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिधीयारथेन रक्ष्योहामित्रा अपबाधमानः प्रभञ्जन्सेनाः प्रमीणो जिउधा जयन्नस्माकमेध्ववितारथानां बलविज्ञाय स्थविरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसत्वासहो जाजेत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिरङ्गोभिदं वज्रबाहुञ्जयन्तमज्मप्रमिणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुरवध्वम् अभिगोत्राणि सहसागा अमानोदयो वीरः शतमन्युरिन्द्रः तुष्यवनः प्रीतनाखाडयुधोऽस्माकगुंसेना अवतु प्रयुत्सु इन्द्रासान्नेता बृहस्पतिर्दक्षिणाजिन्यः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुंसर्ध उग्रह्म महामनसां भुवनस्य बाणाङ्गोखो देवानां जयतामुदस्थात् उद्धरे शयमघवन्नाजिउधा नित्सत्त्वानां मकानां मनागुंसि उद्वित्रहन्वाजिनां वाजिनां निद्रथानां जयता जयन्तु घोघाः। अस्माकमिन्द्रः समृते खुध्वजे क्वस्माकं जायक्षवस्था जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेवा अवताहवेखु अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्वे परेहि अभिप्रेहि निदरे हत्सुशोकैरन्धेनामित्रास्तमसा सचन्ताम् अवस्रष्टा परापत सर्वे ब्रह्म सगुंसिते गच्छामित्रान् प्रपद्यस्व मामीखां कञ्चनोत्सिखः प्रेता जयता नर इन्द्रो वः शर्म जच्छतु उग्रावः सन्तु बाहवो नादृश्यथा सथ असौ जासेना मरुतः परेखामवेतिन ओजसा स्प्रधमाना ताङ्गुहत तमसा प्रवतेन जथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म जच्छतु विश्वाहा शर्म जच्छतु मर्माणि ते ब्रह्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् पुरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु। इति रुद्रे तृतीयोऽध्यायः। अथ तृतीयोऽध्यायः। हरिः ॐ। मासुः सिसानो वृषभो न भीमो घनाघनः शोभणस्सरेखणीनाम्मा सङ्क्रन्दनो निमिख एकवीरः शतगुंसेना अजयत्साकमिन्द्रः सङ्क्रन्दनेनानिमिषेण जिष्णुना जुत्कारेण दुष्यवनेन धिष्णुना तदिन्द्रेण जयत तत्सहध्वं जिउधो नर इखुहस्तेन विष्णा स इखुहस्ते हे शनिखङ्गिभृवसि सगुं स्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टजित्सोमपाबाहुसद्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिधीयारथेन रक्ष्योहामित्रा अपबाधमानः। प्रभञ्जन्सेनाः प्रमीणो जिह्वा जयन्नस्माकमेध्ववितारथानां बलविज्ञाय स्थविरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसत्वासहो जाजैत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिरङ्गोभिदं वज्रबाहुञ्जयन्तमज्मप्रमिणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुरवध्वम् अभिगोत्राणि सहसागा अमानोदयो वीरः शतमन्युरिन्द्रः तुष्यवनः प्रीतना खाडयुधोऽस्माकगुंसेना अवतु प्रयुत्सु इन्द्रासान्नेता बृहस्पतिर्दक्षिणाजिन्यः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्तुग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुंसर्धौग्रह्म महामनसां भुवनस्य बाणाङ्गोखो देवानां जयतामुदस्थात् उद्धरे शयमघवन्नाजिह्वानित्सत्त्वानां मकानां मनागुंसि उद्वित्रहन्वाजिनां वाजिनां निद्रथानां जयता जन्तुघोघाः अस्माकमिन्द्रः समृते खुध्वजे क्वस्माकं जायक्षवस्था जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेवा अवताहवेखु अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्वे परेहि अभिप्रेहि निदरे हत्सुशोकैरन्धेनामित्रास्तमसा सचन्ताम् अवस्रष्टा परापत सर्वे ब्रह्मसगुंसिते गच्छामित्रान् प्रपद्यस्व मामीखां कञ्चनोच्छिखः प्रेता जयता नर इन्द्रो वः शर्म जच्छतु उग्रावः सन्तु बाहवो नादृश्यथा सथ असौ जासेना मरुतः परेखामभेतिन ओजसा स्प्रधमाना ताङ्गुहत तमसा प्रवतेन जथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म जच्छतु विश्वाहा शर्म जच्छतु मर्माणि ते ब्रह्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् पुरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु। इति रुद्रे तृतीयोऽध्यायः। अथ तृतीयोऽध्यायः। हरिः ॐ मासुः शिशानो वृषभो न भीमो घनाघनः शोभणस्सरेखणीनां सङ्क्रन्दनो निमिख एकवीरः शतगुंसेना अजयत्साकमिन्द्रः सङ्क्रन्दनेनानिमिषेण जिष्णुना जुत्कारेण दुष्यवनेन धिष्णुना तदिन्द्रेण जयत तत्सहध्वं जिउधो नर इखुहस्तेन विष्णा स इखुहस्ते हे शनिखङ्गिभृवसि सगुं स्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टजित्सोमपाबाहुसद्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिधीयारथेन रक्ष्योहामित्रा अपबाधमानः प्रभञ्जन्सेनाः प्रमीणो जिह्वा जयन्नस्माकमेध्ववितारथानां बलविज्ञाय स्थविरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसत्वासहो जाजैत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिरङ्गोभिदं वज्रबाहुञ्जयन्तमज्मप्रमिणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुरवध्वम् अभिगोत्राणि सहसागा अमानोदयो वीरः शतमन्युरिन्द्रः तुष्यवनः प्रीतना खाडयुधोऽस्माकगुंसेना अवतु प्रयुत्सु। इन्द्रासान्नेता बृहस्पतिर्दक्षिणाजिन्यः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्तुग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुंसर्धौग्रह्म महामनसां भुवनस्य बाणाङ्गोखो देवानां जयतामुदस्थात् उद्धरेशयमघवन्नाजिधा नित्सत्त्वानां मकानां मनागुंसि उद्वित्रहन्वाजिनां वाजिनां निद्रथानां जयता जन्तुघोघाः। अस्माकमिन्द्रः समृते खुध्वजे क्वस्माकं जाइक्षवस्था जयन्तु। अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेवा अवताहवेखु अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्वे परेहि अभिप्रेहि निदरे हत्सुशोकैरन्धेनामित्रास्तमसा सचन्ताम् अवस्रष्टा परापत सर्वे ब्रह्मसगुंसिते गच्छामित्रान् प्रपद्यस्व मामीखां कञ्चनोत्सिकः। प्रेता जयता नर इन्द्रो वः शर्म जच्छतु उग्रावः सन्तु बाहवो नादृश्यथा सथ असौजासेना मरुतः परेखामभेतिन ओजसा स्प्रधमाना ताङ्गुहत तमसा प्रवतेन जथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमाराभिशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म जच्छतु विश्वाहा शर्म जच्छतु मर्माणि ते ब्रह्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् पुरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु। इति रुद्रे तृतीयोऽध्यायः। अथ तृतीयोऽध्यायः। हरिः ॐ मासुः सिसानो वृषभो न भीमो घनाघनः शोभणस्सरेखणीनां सङ्क्रन्दनो निमिख एकवीरः शतगुंसेना अजयत्साकमिन्द्रः सङ्क्रन्दनेना निमिषेण जिष्णुना जुत्कारेण दुष्यवनेन धिष्णुना तदिन्द्रेण जयत तत्सहध्वं जिउधो नर इखुहस्तेन विष्णा स इखुहस्ते हे शनिखङ्गिभृवसि सगुं स्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टजित्सोमपाबाहुसद्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिधीया रथेन रक्ष्योहामित्रा अपबाधमानः प्रभञ्जन्सेनाः प्रमीणो जिह्वा जयन्नस्माकमेद्ववितारथानां बलविज्ञाय स्थविरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसत्वासहो जाजेत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिरङ्गोभिदं वज्रबाहुञ्जयन्तमज्मप्रमिणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुरवध्वम् अभिगोत्राणि सहसागा अमानोदयो वीरः शतमन्युरिन्द्रः तुष्यवनः प्रीतनाखाडयुधोऽस्माकगुंसेना अवतु प्रयुत्सु इन्द्रासान्नेता बृहस्पतिर्दक्षिणाजिन्यः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्तुग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुंसर्धौग्रह्म महामनसां भुवनस्य बाणाङ्गोखो देवानां जयतामुदस्थात् उद्धरेशयमघवन्नाजिधा नित्सत्त्वानां मकानां मनागुंसि उद्वित्रहन्वाजिनां वाजिनां निद्रथानां जयता जन्तुघोघाः। अस्माकमिन्द्रः समृते खुध्वजे क्वस्माकं जाइक्षवस्था जयन्तु। अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेवा अवताहवेखु। अमीखाञ्चितं प्रतिलोभयन्ति गृहाणाङ्गान्यप्वे परेहि अभिप्रेहि निदरेहत्सुशोकैरन्धेनामित्रास्तमसा सचन्ताम् अवसृष्टा परापत सर्वे ब्रह्म सगुंसिते गच्छामित्रान् प्रपद्यस्व मामीखां कञ्चनोत्सिकः। प्रेता जयता नर इन्द्रो वः शर्म जच्छतु उग्रावः सन्तु बाहवो नादृश्यथा सथ असौ जासेना मरुतः परेखामभेतिन ओजसा स्प्रधमाना ताङ्गुहत तमसा प्रवतेन जथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म जच्छतु विश्वाहा शर्म जच्छतु मर्माणि ते ब्रह्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् पुरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु। इति रुद्रे तृतीयोऽध्यायः। अथ तृतीयोऽध्यायः। हरिः ॐ मासुः सिसानो वृषभो न भीमो घनाघनः शोभणस्सरेखणीनां संक्रन्दनो निमिख एकवीरः शतगुंसेना अजयत्साकमिन्द्रः संक्रन्दनेना निमिषेण जिष्णुना जुत्कारेण दुष्यवनेन धिष्णुना तदिन्द्रेण जयत तत्सह ध्वं जिउधो नर इखुहस्तेन विष्णा स इखुहस्ते हे शनिखङ्गिभृवसि सगुं स्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टजित्सोमपाबाहु सद्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिधीयारथेन रक्ष्योहामित्रा अपबाधमानः प्रभञ्जन्सेनाः प्रमीणो जिउधा जयन्नस्माकमेध्ववितारथानां बलविज्ञाय स्थविरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसत्वासहो जाजेत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिरङ्गोभिदं वज्रबाहुञ्जयन्तमज्मप्रमिणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुरवध्वम् अभिगोत्राणि सहसागा अमानोदयो वीरः शतमन्युरिन्द्रः तुष्यवनः प्रीतना खाडयुधोऽस्माकगुंसेना अवतु प्रयुत्सु इन्द्रासान्नेता बृहस्पतिर्दक्षिणाजिन्यः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्तुग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुंसर्ध उग्रह्म महामनसां भुवनस्य बाणाङ्गोखो देवानां जयतामुदस्थात् उद्धरे शयमघवन्नाजिउधा मकानां मनागुंसि उद्वित्रहन्वाजिनां वाजिनां निद्रथानां जयता जन्तुघोघाः अस्माकमिन्द्रः समृते खुध्वजे अस्माकं जाइक्षवस्था जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेवा अवताहवेखु अमीखाञ्चितं प्रतिलोभयन्ति गृहाणाङ्गान्यप्वे परेहि अभिप्रेहि निदरेहत्सुशोकैरन्धेनामित्रास्तमसा सचन्ताम् अवसृष्टा परापत सर्वे ब्रह्म सगुंसिते गच्छामित्रान् प्रपद्यस्व मामीखां कञ्चनोत्सिकः। प्रेता जयता नर इन्द्रो वः शर्म जच्छतु उग्रावः सन्तु बाहवो नादृश्यथा सथ असौ जासेना मरुतः परेखामभेतिन ओजसा स्प्रधमाना ताङ्गुहत तमसा प्रवतेन जथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव। तन्न इन्द्रो बृहस्पतिरदितिः शर्म यच्छतु विश्वाहा शर्म यच्छतु मर्माणि ते ब्रह्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम्मा पुरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु। इति रुद्रे तृतीयोऽध्यायः। अथ तृतीयोऽध्यायः। हरिः ॐ मासुः सिसानो वृषभो न भीमो घनाघनः शोभणस्सरेखणीनाम्मा संक्रन्दनो निमिख एकवीरः शतगुसेना अजयत्साकमिन्द्रः संक्रन्दनेनानिमिषेण जिष्णुना जुत्कारेण दुष्यवनेन धिष्णुना तदिन्द्रेण जयत तत्सह ध्वं जिउधो नर इखुहस्तेन विष्णा स इखुहस्ते हे शनिखङ्गिभृवसि सगुं स्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टजित्सोमपाबाहुसद्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिधीयारथेन रक्ष्योहामित्रा अपबाधमानः प्रभञ्जन्सेनाः प्रमीणो जिउधा जयन्नस्माकमेद्ववितारथानां बलविज्ञाय स्थविरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसत्वासहो जाजेत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिरङ्गोभिदं वज्रबाहुञ्जयन्तमज्मप्रमिणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुरवध्वम् अभिगोत्राणि सहसागा अमानोदयो वीरः शतमन्युरिन्द्रः तुष्यवनः प्रीतना खाडयुधोऽस्माकगुंसेना अवतु प्रयुत्सु इन्द्रासान्नेता बृहस्पतिर्दक्षिणाजिन्यः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्तुग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुंसर्ध उग्रह्म महामनसां भुवनस्य बाणाङ्गोखो देवानां जयतामुदस्थात् उद्धरे शयमघवन्नाजिउधानित्सत्त्वानां मकानां मनागुंसि उद्वित्रहन्वाजिनां वाजिनां निद्रथानां जयता जन्तुघोघाः अस्माकमिन्द्रः समृते खुध्वजे क्वस्माकं जाइक्षवस्था जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेवा अवताहवेखु अमीखाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यप्वे परेहि अभिप्रेहि निदरे हत्सुशोकैरन्धेनामित्रास्तमसा सचन्ताम् अवस्रष्टा परापत सर्वे ब्रह्म सगुंसिते गच्छामित्रान् प्रपद्यस्व मामीखां कञ्चनोच्छिखः प्रेता जयता नर इन्द्रो वः शर्म यच्छतु उग्रावः सन्तु बाहवो नादृश्यथा सथ असौ जासेना मरुतः परेखामभेतिन ओजसा स्प्रधमान ताङ्गुहत तमसा प्रवतेन यथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म यच्छतु विश्वाहा शर्म यच्छतु मर्माणि ते ब्रह्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम्मा पुरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु। इति रुद्रे तृतीयोऽध्यायः। अथ तृतीयोऽध्यायः। हरिः ॐ मासुः सिसानो वृषभो न भीमो घनाघनः शोभणस्सरेखणीनाम्मा संक्रन्दनो निमिख एकवीरः शतगुंसेना अजयत्साकमिन्द्रः संक्रन्दनेनानिमिषेण जिष्णुना जुत्कारेण दुष्यवनेन धिष्णुना। तदिन्द्रेण जयत तत्सह ध्वंस्युधो नर इखुहस्तेन विष्णा स इखुहस्ते हे शनिखङ्गिभृवसि सगुं स्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टजित्सोमपाबाहुसद्युग्रधन्वा प्रतिहिताभिरस्ता बृहस्पते परिधीया रथेन रक्ष्योहामित्रा अपबाधमानः प्रभञ्जन्सेनाः प्रमीणो जिह्वा जयन्नस्माकमेध्ववितारथानां बलविज्ञाय स्थविरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसत्वासहो जाजेत्रमिन्द्ररथमातिष्ठ गोवित गोत्रभिरङ्गोभिदं वज्रबाहुञ्जयन्तमज्मप्रमिणन्तमोजसा इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो अनुसगुरवध्वम् अभिगोत्राणि सहसागा अमानोदयो वीरः शतमन्युरिन्द्रः तुष्यवनः प्रीतनाखाडयुधोऽस्माकगुंसेना अवतु प्रयुत्सु इन्द्रासान्नेता बृहस्पतिर्दक्षिणाजिन्यः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्तुग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुंसर्ध उग्रह्म महामनसां भुवनस्य बाणाङ्गोखो देवानां जयतामुदस्थात् उद्धरे शयमघवन्नाजिह्वा नित्सत्त्वानां मकानां मनागुंसि उद्वित्रहन्वाजिनां वाजिनां निद्रथानां जयता जन्तुघोघाः अस्माकमिन्द्रः समृते खुध्वजे क्वस्माकं जाइक्षवस्था जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मा उदेवा अवताहवेखु अमीखाञ्चितं प्रतिलोभयन्ति गृहाणाङ्गान्यप्वे परेहि अभिप्रेहि निदरे हत्सुशोकैरन्धेनामित्रास्तमसा सचन्ताम् अवस्रष्टा परापत सर्वे ब्रह्मसगुंसिते गच्छामित्रान् प्रपद्यस्व मामीखां कञ्चनोत्सिखः प्रेता जयता नर इन्द्रो वः शर्म जच्छतु उग्रावः सन्तु बाहवो नादृश्यथा सथ असौ जासेना मरुतः परेखामभेतिन ओजसा स्प्रधमाना ताङ्गुहत तमसा प्रवतेन जथामि अन्यो अन्यन्न जानन्न यत्र बाणाः सम्पतन्ति कुमारा विशिखा इव तन्न इन्द्रो बृहस्पतिरदितिः शर्म जच्छतु विश्वाहा शर्म जच्छतु मर्माणि ते ब्रह्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम् पुरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तु। इति रुद्रे तृतीयोऽध्यायः।